ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिः हृदिवं दोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे सर्वादौ अस्माभिः तत्र सूत्रं पठितं तु पश्यता हैः पूजायाम् इति। तत्र उक्तम् एभिः युक्तं नाम तु पश्यता हैः युक्तं तिङन्तं न निहन्यते पूजायाम् इति। आदः स्वधामनु पुनर्गर्भत्वमेरिरे इति उदाहरणं दृष्टं। ततः सूत्रं पठितम् अहो च एतद्योगे नानुदात्तं पूजायाम् इति सूत्रस्य अर्थः दृष्टः। अहो देवदत्तः पचति शोभनम् इति उदाहरणं दृष्टं। ततः शेषे विभाषा इति अग्रिमं सूत्रं पठितम्। अहो इत्यनेन युक्तं तिङन्तं वा अनुदात्तम् अपूजायाम् इति अस्य अर्थः दृष्टः। अहो कटं करिष्यति इति सूत्रस्य अर्थः दृष्टः। ततः पुरा च परीप्सायाम् इति अग्रिमं सूत्रं पठितम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः यत् परीप्सायां गम्यमानायां नाम त्वरायां गम्यमानायां पुरा शब्देन युक्तं यत् तिङन्तं भवति तस्य विकल्पेन सर्वानुदात्तता भवति इति। उदाहरणानि तु अस्य दृष्टानि तत्र अधीष्वमाणवक पुरा विद्योतते विद्युत्। सूत्रार्थः तत्र वस्तुतः मूलेऽपि उक्तः पुरेत्यनेन युक्तं वानुदात्तं त्वरायाम् इति। तत्र अधीष्वमाणवक पुरा विद्योतते विद्युत् इत्यत्र उक्तं निकटगामिन्यत्र पुरा शब्दः। ततः प्रत्युदाहरणानि दृष्टानि परीप्सायां किं न तेन स्म पुराधीयते चिरातीते अत्र पुरा। तदनन्तरं सूत्रं पठितं नन्वित्यनुज्ञैषणायां तस्य अर्थः दृष्टः। नन्वित्यनेन युक्तं तिङन्तं नानुदात्तम् अनुज्ञाप्रार्थनायां ननु गच्छामि भोः अनुजानीहि मां गच्छन्तमित्यर्थः। अन्विति किं नाम तत्र अन्वित्यनुज्ञैषणायाम् इति कुतः उक्तम्? अकार्षीः कटं त्वं ननु करोमि पृष्ठप्रतिवचनमेतत् नाम अत्र तत्र अनुज्ञैषण नास्ति, प्रतिवचनत्वम् अत्र वर्तते इति कृत्वा तत्र अनुदात्तनिषेधः न प्रवृत्तः। ततः सूत्रं पठितं किङ्क्रिया प्रश्ने अनुपसर्गमप्रतिषिद्धम् इति। सूत्रस्य अर्थः दृष्टः। क्रियाप्रश्ने वर्तमानेन किं शब्देन युक्तं तिङन्तं नानुदात्तं किं द्विजः पचत्याहोस्विद्गच्छति इति उदाहरणं दृष्टं। ततः क्रियेति किं साधनप्रश्ने मा भूत् किं भक्तं पचत्यपूपान् वा। प्रश्ने किं पठति क्षेपोऽयं नाम अत्र क्षेपः वर्तते। क्षेपार्थे किं प्रयुक्तः इति भावः। ततः अनुपसर्गं किं प्रपचति उत प्रकरोति। ततः उक्तम् अप्रतिषिद्धं किं द्विजो न पचति इति तत्र अस्य सूत्रस्य प्रत्युदाहरणानि दृष्टानि। तदनन्तरं सूत्रं पठितं लोपे विभाषा किमो प्रयोगे उक्तं वा इति सूत्रस्य अर्थः दृष्टः। देवदत्तः पचत्याहोस्वित् पठति इति तत्र उदाहरणं दृष्टं।
तदनन्तरं सूत्रं पठितम् एहि मन्ये प्रहासे लृट् इति। एहि मन्ये इत्यनेन युक्तं लृडन्तं नानुदात्तं क्रीडायाम् इति सूत्रस्य अर्थः दृष्टः। ततः एहि मन्ये भक्तं भोक्ष्यसे भुक्तं त्वतिथिभिः भुक्तं तत् त्वतिथिभिः इति अस्य सूत्रस्य उदाहरणमत्र अस्माभिः दृष्टम्। उदाहरणमेव दृष्टमस्ति। प्रत्युदाहरणविचाराः तु अत्र कर्तव्याः सन्ति। प्रत्युदाहरणानि द्रष्टव्यानि सन्ति, विचारणीयानि सन्ति। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। देवदत्तः पचति आहोस्वित् पठतीति। अत्र पक्षे निघातः पक्षे धातुस्वरेणाद्युदात्तता किंशब्दाप्रयोगात् अप्राप्तविभाषेयम् यद्वा तस्य अप्रयोगेऽपि अर्थेन योगात् प्राप्तविभाषा। पूर्वसूत्रस्थानि प्रत्युदाहरणानि किंशब्दं त्यक्त्वा अत्र योजनीयानि। एहि एहि मन्ये इत्यनेन युक्तमिति समुदायाभिप्रायमेकवचनम् अन्यथा आख्याते द्वे आङ् चापर इति बहुवचनप्रसङ्गः। एहि मन्ये भक्तं भोक्ष्यस इति मन्यसे भोक्ष्ये इत्यर्थे प्रहासे च मन्योपपदे इत्यादिना मन्ये भोक्ष्ये इति पुरुषव्यत्ययः इति तत्र एतावान् विशेषः नाम एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे तृतीयः पाठः तिङन्तस्वरप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् तिङन्तस्वरप्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः आरब्धः भवति। अस्मिन् चतुर्थे पाठे तदेव गतपाठे आरब्धस्य एहि मन्ये प्रहासे लृट् इत्यस्य सूत्रस्य दलकृत्यं द्रष्टव्यं वर्तते। तत्र प्रहासे किम् इति यद्यपि मूले तत्र पृच्छ्यमानं वर्तते, तथापि व्याख्याता अत्र किं कथयन्नस्ति इति पश्यामः। कथयति इदञ्च वृत्तिकारमतरीत्या प्रत्युदाहरणम्। इदं नाम किम्? एहि मन्ये भक्तं भोक्ष्यसे एवं खलु। एहि मन्ये भक्तं भोक्ष्यसे भुक्तं तत् त्वतिथिभिः। वस्तुतः एतत्तु तत्र उदाहरणं वर्तते, तस्य चर्चा तु सम्पन्ना वर्तते। इदञ्च इत्यतः यद् कथयन्नस्ति खलु तत् प्रत्युदाहरणविषये उच्यमानं वर्तते। नैव, वस्तुतः यत् प्रकृते उदाहरणत्वेन मूले प्रदत्तं वर्तते तद् प्रत्युदाहरणं भवति इति वृत्तिकारमतं वर्तते। पश्यामः किं कथयति। इदञ्च वृत्तिकारमतरीत्या प्रत्युदाहरणं तन्मते उत्तमोपादानं स्यात् तन्त्रत्वात्। उत्तमोपादानम् उत्तमस्य पुरुषस्य उपादानम् उपादानग्रहणं स्यात् तन्त्रत्वात्। तन्त्रत्वात् नाम प्राधान्यात्। भाष्ये तु एहि मन्ये रथेन यास्यति इति प्रत्युदाहरणं। भाष्ये एवं रीत्या प्रत्युदाहरणं दृश्यते। तत्रायमर्थः त्वं रथेन यास्यसीत्यहं मन्ये एहि इत्यर्थः इति भाष्यदृष्ट्यापि अत्र प्रत्युदाहरणविचारः वृत्तौ च प्रत्युदाहरणविचारः कृतः वर्तते। तत्र नाम चर्चा कृता वर्तते। सम्यक्। अग्रे किं कथयति इति चेत् अग्रे कथयति व्याख्याता गत्यर्थलोटा लृडित्यनेनैव सिद्ध इति। मूले पश्यामः गत्यर्थलोटा लृट् इत्यनेनैव सिद्धे नियमार्थोऽयमारम्भः अयमारम्भः नियमार्थः भवति इति। तत्र अचिरेण वयम् एतत् सूत्रं पठिष्यामः। गत्यर्थलोटा लृण् चेत् कारकं सर्वान्यत् इति। तस्य अर्थः भवति यत् गत्यर्थानां लोटा युक्तं तिङन्तं नानुदात्तं। यत्रैव कारके लोट् तत्रैव लृडपि चेत् इति पठिष्यते अग्रे। तर्हि तेनैव अत्र सिद्धे
नियमार्थोऽयमारम्भः नाम सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति इति खलु उच्यते। तर्हि तत्र उच्यते कः नियमः इति चेत् एहि मन्ये युक्ते प्रहासे एव नान्यत्र। नाम एहि मन्ये युक्ते, एहि मन्ये इति आभ्यां युक्ते अपि च प्रहासे एव नान्यत्र। एहि मन्यसे ओदनं भोक्ष्ये इत्यत्र न इति भावः। अत्र मन्यसे इति अस्ति, अपि च प्रहासविषयोऽपि प्रकृते नास्ति। सम्यक्। व्याख्याता कथयति आङ् पूर्वाद् इणः लोट् सिपः हिः। अत्र एहि इत्यस्य नाम एहि इत्यस्य रूपसिद्धिम् उक्तवान्। गत्यर्थत्वात् गत्यर्थलोटेति सिद्धमित्यर्थः। एहि इत्यत्र आङ्ः परत्वात् इहि इत्यत्र निघातः नाम तस्य निघातः सर्वानुदात्तता भवति। इहि इत्यस्य आ इहि इत्यत्र गुणः भवति खलु। मन्ये इति मनज्ञाने अनुदात्तेत् एवं खलु। ष्यन्नन्तत्वात् आद्युदात्तत्वं तास्यनुदात्तेत् इति अदुपदेशात् परत्वात् इट् अनुदात्तः अदुपदेशात् परत्वादिडनुदात्तः इति। तर्हि एवं प्रकृते नियमः क्रियते एतेन सूत्रेण। यतः वयं पठन्तः स्मः प्रारम्भः भवेत् सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति इति एतत् सूत्रगतः विशेषः भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। जात्वा मूले पश्यामश्चेत् सूत्रं भवति जात्वपूर्वम् इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। जातु इति प्रथमं पदम् अव्ययभूतं भवति। अपूर्वम् इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र अविद्यमानं पूर्वं यस्मात् तत् अपूर्वम् इति बहुव्रीहिः अवगन्तव्यः। तिङ् तिङः इत्यतः तिङ्, नलुट् इत्यतः न, अनुदात्तं सर्वमपादादौ पदात् पदस्य एते च अधिकाराः अत्र अनुवर्तन्ते। ततः सूत्रस्य अस्य अर्थः द्रष्टव्यः। किं कथयति मूले अविद्यमानपूर्वं यत् जातु तेन युक्तं नानुदात्तम् इति। नाम यस्मात् पूर्वं किमपि पदं न भवति तादृशः यः जातुशब्दः तेन जातुशब्देन युक्तं तिङन्तं सर्वानुदात्ततां न भजते। अत्र व्याख्याता कञ्चन विशेषं कथयन् अस्ति, तं पश्यामः। कथयति अपूर्वम् इत्येतत् जातुशब्दस्यैव विशेषणं न तिङन्तस्य। आहो उताहो इति सूत्रे आहो उताहो चानन्तरम् इति पठिष्यते खलु सूत्रमग्रे। इति सूत्रे अनन्तरग्रहणज्ञापकात्, अन्यथा तत्रापि अपूर्वमिति अनुवृत्तेः एव केवलतिङन्तस्य आनन्तर्यं लभ्यते इति किन्तेन, नाम अनन्तरग्रहणेन किम् इति। आहो उताहो इताभ्यां युक्तं तिङन्तं नानुदात्तम् इति तत्र उच्यते। युक्त्या च प्रकृते, नाम तत्र अनन्तरग्रहणज्ञापकादेव च प्रकृते अर्थः सम्पाद्यते यत् अपूर्वमिति एतत् जातुशब्दस्यैव विशेषणं भवति, न तु तिङन्तस्य इति भावः। अग्रे कथयति ननु शेषे विभाषा वक्ष्यति आभ्यां युक्तं व्यवहितं तिङन्तं वानुदात्तम् इति अग्रे
वक्ष्यते। आहोताहो चानन्तरम् एतदनन्तरं तत्र शेषप्रक्लृप्त्यर्थं तत् स्यात्। नाम शेषप्रकृत्यर्थं नाम शेषत्वेन तत्र किं परिगणनीयम् एवं खलु। शेषपदार्थः तत्र ज्ञातः भवतु, तच्च आहोताहो चानन्तरम् इत्यत्र अनन्तरभिन्नः शेषपदार्थः तत्र ग्राह्यः भवेत्, तदर्थं तत् स्यात्। तत् किं स्यात् नाम अनन्तरग्रहणं स्यात्। तत् स्यात्। किमुक्तवान्? ननु शेषे विभाषा वक्ष्यति, तत्र शेषप्रक्लृप्त्यर्थं तत् स्यात्। शेषे विभाषा कश्च शेषः अत्र नाम स्पष्टप्रतिपत्त्यर्थं तत् स्यात् एतदनन्तरम् अर्धविरामः स्थापनीयः। शेषे विभाषा एतदनन्तरम् अर्धविरामः स्थापनीयः। नाम शेषे तत् स्यात्, शेषे विभाषा नाम अग्रे सूत्रं यद् वक्ष्यते तत् कश्च शेषः, तत्र शेषः कः? सान्तरं शेषः इति अन्तरेणाप्यनन्तरग्रहणं प्रक्लृप्तः शेषः। कथम्? अपूर्वम् इति प्रकृतं सपूर्वः शेषः इति तदेतत् सकलमभिप्रेत्य आह। अत्र किञ्चित् मध्ये अर्धविरामस्य प्रश्नवाचकचिह्नस्य अपि अवधानेन इमाः पङ्क्तयः अवगन्तव्यः। पश्यन्तु पुनः इतः पुनः वदामि। अन्यथा तत्रापि अपूर्वम् इति अनुवृत्तेः एव केवलतिङन्तस्य आनन्तर्यं लभ्यते इति किं तेन नाम अनन्तरग्रहणेन किम् इत्युच्यते। अग्रे पृच्छति, ननु शेषे विभाषा वक्ष्यते, तत्र शेषप्रक्लृप्त्यर्थं तत् स्यात् एवं खलु। नाम शेष इत्येतस्य प्राप्त्यर्थं अथवा लाभार्थं तत् स्यात्। किं स्यात्? अनन्तरग्रहणं स्यात्। शेषे विभाषा कश्च शेषः नाम शेषः कः? सान्तरं शेष इति। अनन्तरं तु आहो उताहो इत्यत्र उक्तः, आनन्तर्यविषयः तु तत्र उक्तः। अत्र सान्तरं शेषः इति। अन्तरेणापि अनन्तरग्रहणं प्रक्लृप्तः शेषः नाम तथा न, यदि अन्तरग्रहणं विना अनन्तरग्रहणं न क्रियते चेदपि शेषः प्रक्लृप्तः भवति, नाम प्रकृते लब्धः भवति। कथम्? अपूर्वमिति प्रकृतं नाम अपूर्वमिति अत्र लभ्येत खलु, सपूर्वः शेषः इति। तेन सपूर्वः इति शेषः लप्स्यते एव खलु। अपूर्वं तत्र अस्मात् सूत्रात् जात्वपूर्वम् इत्यतः गमिष्यति, सपूर्वः इति शेषः तत्र लप्स्यते एव। अतः अन्ततः शेषपदार्थज्ञानाय तत्र अनन्तरग्रहणम् इति न, परन्तु अनन्तरग्रहणज्ञापकात् तत्र ज्ञायते यत् अपूर्वम् इत्येतत् जातुशब्दस्यैव विशेषणं भवति, न तु तिङन्तस्य प्रकृते। तत्रापि तथैव एवं रीत्या अत्र अवगन्तव्यम्। तदेतत् सकलमभिप्रेत्य आह अविद्यमानं यज्जात्विति। अतः एतावन्तं विषयं मनसि कृत्य अत्र इत्थं सूत्रार्थः द्रष्टव्यः भवति। अविद्यमानपूर्वं यज्जातु तेन युक्तं नानुदात्तम् इति उच्यते। जातु भोक्ष्यसे इत्यस्ति। तर्हि प्रकृते अपि अतिङन्तात् परतः भोक्ष्यसे इति तिङन्तं पदं भवति। तस्य तिङन्तस्य पदस्य तत्र यथा तिङतिङः इत्यनेन सर्वानुदात्तता न स्यात्, तदर्थं जात्वपूर्वम् इत्यनेन निषेधः क्रियते। तर्हि भोक्ष्यसे इति क्रियापदं वर्तते। कथयति खलु, अदुपदेशात् परत्वात् से इत्यस्य निघातः, से इति अनुदात्तः भवति इति भावः। सम्यक्। मध्योदात्तं पदं जातुशब्दो निपातत्वात् आद्युदात्तः इति न। भोक्ष्यते इत्यत्र मध्योदात्तता भवति। मध्योदात्तं पदम् एतदनन्तरं पूर्णविरामः अथवा अर्धविरामः, पूर्णविरामः एव युज्येत। जातुशब्दो निपातत्वात् आद्युदात्तः, तस्य तु आद्युदात्तता भवति इति भावः। कथयति, कटं जातु करिष्यसीति कटशब्दः फिट्त्वात् अन्तोदात्तः, फिषोन्तोदात्तः इति पठ्यते खलु। अतः तेन अस्य
अन्तोदात्तता भवति इति भावः। एवं खलु। प्रत्युदाहरणम् अपूर्वं किं कटं जातु करिष्यसि इत्यत्रैव कथयनस्ति। कटं जातु व्याख्याता कटं जातु करिष्यसि इति कटशब्दः पीठस्वरेण अन्तोदात्तः भवति। अस्तु, तर्हि प्रत्युदाहरणं यद् मूले कृतं वर्तते तत् अपूर्वं नास्ति, तस्मात् पूर्वम् अन्यत् किञ्चन पदं वर्तते, तत् किं कटम् इति वर्तते। अतः प्रकृते जात्वपूर्वमिति निषेधः न प्रवर्तते, अपि तु तिङ् इत्यनेन करिष्यसि इत्यस्य सर्वानुदात्तता भवति अथवा निघातः भवत्येव इति भावः। इति एतावान् विशेषः जात्वपूर्वम् इति सूत्रगतः भवति। एवं खलु। ततः अनन्तरम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति किं वृत्तं। मूले पश्यामश्चेत् किं वृत्तं च चिदुत्तरम् इति अस्ति सूत्रं। तत्र किं वृत्तम् इति प्रथमाविभक्तेः एकवचनान्तं भवति, च इति अव्ययपदं भवति, चिदुत्तरम् इति च प्रथमाविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति वृत्तम् इति अधिकरणे क्तः। किमो वृत्तं किं वृत्तं, षष्ठी समासः। किमो वृत्तं किं वृत्तम् अधिकरणवाचिनश्च इति कर्तरिषष्ठी। किमः इति कर्तरिषष्ठी वर्तते। अधिकरणवाचिना च इति समासनिषेधे प्राप्ते अस्मादेव निपातनात् समासः। षष्ठी नाम तत्र षष्ठीसमासनिषेधप्रकरणे अधिकरणवाचिना च इति खलु उच्यते, तेन समासनिषेधः प्राप्तः, परन्तु अस्मादेव अत्र निपातनात् प्रकृते समासः निर्वाह्यः, समासः वक्तव्यः। अग्रे कथयति इह जात्वपूर्वम् इत्यतः अपूर्वमिति वर्तते, तद्व्याचष्टेन व्याख्याति अविद्यमानपूर्वमिति। अपि च तद् अपूर्वमिति आयाति, किञ्च तिङ् इत्यतः तिङ् इति लभ्यते, न लुट् इत्यतः न, अनुदात्तं सर्वमपादादौ इति पदात् परस्य इति एतद्द्वयं च अत्र अनुवर्तते इति भावः। सम्यक्। इति एतावान् विशेषः नाम अनुवृत्तिसम्बद्धः भवति। सूत्रार्थः द्रष्टव्यः। अविद्यमानपूर्वं चिदुत्तरं यत् किं वृत्तं तेन युक्तं तिङन्तं नानुदात्तम् इति। इदानीम् अत्र मूले किं वृत्तं नाम किम् इत्येतस्मिन् विषये इतोपि उच्यमानं वर्तते। ततः पूर्वं व्याख्याता कथयति यदि किं शब्दो वर्तते तत्सर्वं गृह्यते तर्हि किमीयः किन्तराम् इत्यादेः अपि प्रसङ्गः स्यादिति मत्वा परिसञ्चष्टे विभक्त्यन्तम् इत्यादि मूले द्रष्टव्यं। विभक्त्यन्तं डतरडतमान्तं किमो रूपं किं वृत्तम् इति। एवं खलु। विभक्त्यन्तं भवेत् नाम किं वृत्तम् इत्यनेन किं ग्राह्यं, विभक्त्यन्तं भवेत् डतरप्रत्ययान्तं डतमप्रत्ययान्तं वा भवेत् किमः रूपं यत् तादृशं प्रकृते किं वृत्तं गृह्यते इति। एवं खलु। तर्हि निमित्तानि ज्ञातानि खलु। अविद्यमानपूर्वं चिदुत्तरं, पूर्वं यत्किमपि पदं न भवेत्, चित् यस्माच्च परतः भवेत्, यत् किं वृत्तं तेन युक्तं, यत् किं वृत्तं कीदृशमिति विभक्त्यन्तं डतरडतमान्तं किमो रूपं किं वृत्तम् इत्युक्तमेव। तेन युक्तं तिङन्तं नानुदात्तं। तस्य तिङः इत्यनेन यदि सर्वानुदात्तता प्राप्ता भवति सा अत्र न भवति इति भावः। समीचीनं। ततः उदाहरणं पश्यामः। उदाहरणे इतोपि स्पष्टता भविष्यति। कश्चिद् भुङ्क्ते इत्यस्ति। प्रकृते कः इति किं शब्दस्य प्रथमविभक्तेः एकवचनान्तं रूपं वर्तते। तस्मात् परतः चित् इति अपि प्रयुक्तः वर्तते। ततः अनन्तरं भुङ्क्ते इति क्रियापदमपि अस्ति।
कश्चित् इत्यतः पूर्वम् अन्यत् किमपि पदमपि नास्ति। अतः तादृश कश्चित् इति शब्देन योगे सति किं वृत्तं चेदुत्तरम् इत्यनेन तत्र भुङ्क्ते इत्येतस्य तिङ् इत्यनेन या सर्वानुदात्तता प्राप्ता आसीत् तस्याः निषेधः क्रियते। अपि च प्रकृते प्रत्ययस्य भुङ्क्ते इत्यत्र प्रत्ययस्य उदात्तत्वात् ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातः भवति इति भावः। उदाहरणान्तरमस्ति कतरश्चित् इति। कतरश्चित् भुङ्क्ते इति अस्ति खलु। भुङ्क्ते इत्यस्य अन्वयः सर्वत्र। अतः प्रकृतेपि तथैव चिदन्तः वर्तते किं वृत्तशब्दः, किं शब्दात् डतर् प्रत्यये सति कतर इति सिद्ध्यति इति वयं जानीमः। ततः पूर्वं किञ्चन पदं नास्ति, अतः भुङ्क्ते इत्यत्र तिङ् इत्यनेन सर्वानुदात्तता या प्राप्ता तस्याः निषेधः भवति इति। सम्यक्। ततः कथमश्चिद्वा भुङ्क्ते इति अग्रे अस्ति उदाहरणं। तत्रापि भुङ्क्ते इति इत्येतस्य अनुषङ्गः नाम तदपि अत्र अवगन्तव्यम्। अतः प्रकृतेपि भुङ्क्ते इत्येतस्य तिङ् इत्यनेन सर्वानुदात्तता या भवति सा न भवति, अपि तु पूर्वत् तत्र प्रत्ययस्य उदात्तत्वात् अनुदात्तं पदमेकवर्जमिति शेषनिघातः भवति इति भावः। एवं खलु। अग्रे कथयति मूले चिदुत्तरं किं को भुङ्क्ते इति। अत्र कः एतदनन्तरं चित् नास्ति। सम्यक्। अपूर्वम् इत्येव रामः किञ्चित् पठति। अत्र किञ्चित् एतस्मात् पूर्वं रामः इति पदम् अस्ति इति कृत्वा प्रकृते अपि अयं किं वृत्तं च चिदुत्तरम् इति निषेधः न प्रवर्तते, अपि तु तिङ् इत्यनेन सर्वानुदात्तता अथवा निघातः भवत्येव भुङ्क्ते पठति इत्यत्र च। नाम को भुङ्क्ते इति प्रथमे प्रत्युदाहरणे, रामः किञ्चित् पठति इत्यत्र पठति इति द्वितीये च प्रत्युदाहरणे सर्वनिघातः सर्वानुदात्तता एव भवति इति भावः। एवं खलु। अत्र तदेव व्याख्यानवशात् नाम तत्र उक्तं खलु वृत्तमिति अधिकरणे कृतः। किमो वृत्तं किं वृत्तम् एतद् अधिकरण स्वीकारकारणात् लक्ष्यानुरोधेन च विभक्त्यन्तं डतरडतमान्तं किमः रूपं किं वृत्तम् अत्र गृह्यते इति ग्राह्यं। विभक्त्यन्तं डतरडतमान्तं च इति वक्तव्यमिति अहं चिन्तयामि। यतः एकत्रैव सर्वविधानि अपि निमित्तानि इमानि उपेक्षितानि इति तथा चेत् तर्हि तु कश्चित् भुङ्क्ते इति न सिद्ध्येत् खलु। तत्र डतरः वा डतमो वा नास्ति। एवं खलु। इत्यपि अत्र ईषत् सूक्ष्मा दृष्टिः कर्तव्या इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र ग्रन्थकारः क्षन्तव्यः व्याख्याता अग्रिमसूत्रविषये चर्चां न कुर्वन्नस्ति। ज्ञापककारणात् जात्वपूर्वमित्यत्रैव आहो ताहो इति सूत्रविषये सः किञ्चित् उक्तवान्। वयं तावत् यथाक्रमम् अग्रिमं सूत्रं पठामः। मूले सूत्रं दृश्यते आहो उताहो चानन्तरम् इत्यस्ति। आहो उताहो च नाम एतत् त्रयमपि अव्ययं भवति। अनन्तरम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। अविद्यमानम् अन्तरम् अन्तरं नाम व्यवधानं यस्य तद अनन्तरं बहुव्रीहिः भवति। जात्वपूर्वमित्यतः अपूर्वमित्यनुवर्तते। तिङ् इत्यतः तिङ् इत्यनुवर्तते। नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ पदस्य पदात् एते च अधिकाराः अत्र सम्बध्यन्ते। सम्यक्। सूत्रस्य अर्थः द्रष्टव्यः। मूले पश्यन्तु। आहो उताहो इत्याभ्यां युक्तं तिङन्तं
नानुदात्तम् अनुदात्तं न भवति इति भावः। आभ्यां पूर्वं कोऽपि शब्दोऽपि न स्यात्, अपि च तिङन्तम् आभ्यां परतः विद्यमानं यद् भवति तत् अव्यवहितमेव स्यात्, व्यवहितं न स्यात् इति भावः। एवं खलु। तत्र कथयति अनन्तरमित्येव, एवं खलु। आदौ उदाहरणं पश्यामः मूले। आहो उताहो वा भुङ्क्ते, वाक्यद्वयं भवति अत्र। आहो भुङ्क्ते उताहो भुङ्क्ते, एवं खलु। अतः प्रकृते सर्वाणि निमित्तानि सन्ति, अतः तिङतिङः इति प्राप्ता सर्वानुदात्तता न भवति, अपि तु प्रकृते तत्र प्रत्ययस्वरः यः उदात्तः अस्ति भुङ्क्ते ते इत्यत्र, तस्य शिष्टस्वरत्वानन्तरं अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः च अवगन्तव्यः। किमुक्तम् अनन्तरमित्येव, एवं खलु। अव्यवहितमेव अपेक्षितं, नान्यथा इति। शेषे विभाषां वक्ष्यति, शेषार्थे विभाषा नाम विकल्पः अग्रे वक्ष्यते। अग्रे कथयति अपूर्वेति किम्, देव उताहो वा भुङ्क्ते इत्यस्ति। अपूर्वेति किं, देव आहो, देव आहो भुङ्क्ते। तर्हि अत्र आहो एतस्मात् परतः अव्यवहितं तिङन्तं तु अस्ति भुङ्क्ते, परन्तु तस्मात् पूर्वम् अन्यत् पदं वर्तते देव इति। तत्र सम्बोधने पदं भवति देव, अतः अपूर्वत्वम् अस्य आहो इत्येतस्य नास्ति इति कृत्वा प्रकृते आहो उताहोनानन्तरमिति निषेधः न प्रवर्तते, अपि तु तिङतिङः इत्यनेन सर्वानुदात्तता एव भवति इति भावः। समीचीनम्। इति अयमत्र भवति कश्चन विशेषः। अग्रिमं सूत्रम् अत्र द्रष्टव्यम्। अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता शेषे वि इत्युक्त्वा। मूले सूत्रं पश्यामश्चेत् सूत्रं भवति शेषे विभाषा इति, एवं खलु। अत्र शेषे इति सप्तम्यन्तं पदं भवति, विभाषा इति प्रथमान्तं पदं भवति। सम्यक्। तत्र प्रकृते आहो उताहो चानन्तरम् इत्यतः आहो उताहो इत्यनुवर्तते, जात्वपूर्वम् इत्यतः अपूर्वम् इत्यनुवर्तते, तिङतिङः इत्यतः तिङ् इत्यनुवर्तते, नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ पदात् पदस्य एते च अधिकाराः अत्र सम्बध्यन्ते। सूत्रार्थः द्रष्टव्यः। आभ्यां युक्तं व्यवहितं तिङन्तं वानुदात्तम् इति। पूर्वं तु अव्यवहितम् इत्युक्तं खलु। यदि पूर्वम् अनन्तरं न अव्यवहितम् इत्युक्तं। यदि अव्यवहितम् अस्ति तर्हि तादृशं तिङन्तम् आभ्यां युक्तम् अथवा आभ्यां योगे सति, आभ्यां न आहो उताहो इति विकल्पेन अनुदात्तं भवति इति भावः। व्याख्याता कथयति अनन्तरापेक्षं शेषत्वमित्याह व्यवहितमिति। नाम पूर्वम् अनन्तरमित्युक्तं तर्हि अत्र अव्यवहितं, पूर्वम् अव्यवहितम् इत्युक्तं चेत् अत्र व्यवहितम् इति शेषपदार्थसङ्कलनया लभ्यते। एवं खलु। आहो देवः पचति, क्षन्तव्यः। एवम् आहो देवः पचति, तर्हि अत्र तदेव नाम व्यवधानं वर्तते। आहो अपि च पचति इत्यनयोः मध्ये देवः इत्यनेन व्यवधानं वर्तते। अतः व्याख्याता कथयति पक्षे धातुस्वरेण आद्युदात्तम् इति भवति। पचति इत्येतस्य आद्युदात्तता भवति पक्षे। पक्षे अपरस्मिन् पक्षे च तदेव सर्वानुदात्तता भवति इति भावः। इति एतत् सूत्रगतः विशेषः भवति।
अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। कथयति गत्यर्थ। मूले पश्यामश्चेत् सूत्रं भवति गत्यर्थलोटा लृण्णचेत् कारकं सर्वान्यत् इत्यस्ति। सूत्रस्य पदपरिचयः ज्ञेयः। तत्र गत्यर्थलोटा इति तृतीयाविभक्तेः एकवचनान्तं पदं भवति। गत्यर्थलोटा लृट् इति द्वितीयं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं। न इति अव्ययं, चेत् इत्यपि अव्ययं, कारकम् इति प्रथमान्तं, सर्वान्यत् इति अपि प्रथमाविभक्तेः एकवचनान्तं भवति। गतिः अर्थः येषान्ते गत्यर्थाः। गत्यर्थानां लोट्, गत्यर्थलोट् तेन गत्यर्थलोटा। सम्यक्। बहुव्रीहि गर्भषष्ठी तत्पुरुषसमासः अत्र अवगन्तव्यः। सर्वञ्च तदन्यच्च सर्वान्यत् कर्मधारयः अत्र भवति। तिङ् इत्यतः तिङ् इत्यनुवर्तते। अपि च तत्र नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ इति सूत्रं पदात् पदस्य इति एतद् अधिकारद्वयं च अत्र अनुवर्तते। तद् व्याख्याता कथयति गतिः अर्थः येषाम् इति विग्रहः गत्यर्थलोटा युक्तम् इति। एवं खलु। अग्रे या पङ्क्तिः व्याख्यात्रा आरब्धा खलु योगः पुनरर्थद्वारको निमित्तनिमित्तिभावः। ततः पूर्वं कश्चन पाठः लुप्तः अस्ति, नाम मूलं प्रति इङ्गितं करोति। ततः पूर्वं कथं गत्यर्थलोटा युक्तमिति। अतः नूनं तत्र भवन्तः नाम सुबोधिनी व्याख्यायां तु विशिष्य पाठभेदं पुरतः एव स्थापयेयुः, यदि इदं पुस्तकं भवतां पुरतः अस्ति तर्हि। मोतिलालबनारसिदास्। अस्तु, गत्यर्थलोटा युक्तमिति नाम सूत्रार्थः अवलोक्यते खलु मूले। गत्यर्थानां लोटा युक्तं तिङन्तं नानुदात्तं यत्रैव कारके लोट् तत्रैव लृडपि चेत्। एवं खलु। अस्तु, आदौ गत्यर्थलोटा युक्तम् एतदनन्तरम् एषा पङ्क्तिः योजनीया व्याख्यायाः। का? योगः पुनरर्थद्वारको निमित्तनिमित्तीभावः। नाम निमित्तनिमित्तीभावः अर्थद्वारकः, अर्थद्वारकः निमित्तनिमित्तीभावः अत्र योगः ग्राह्यः। तद् उदाहरणेषु स्फुटीभविष्यति। अग्रे कथयति लोडन्तवाच्यं हि निमित्तं। तद् कथयति पश्यन्तु। लोडन्तवाच्यं हि निमित्तं लृडन्तवाच्यस्य न चेत् कारकम्। लोडन्तवाच्यं हि निमित्तं लृडन्तवाच्यस्य एतदनन्तरं पूर्णविरामः अस्ति अत्र, अन्यथा भ्रमः जायते पङ्क्तेः अवगमने। लोडन्तवाच्यं निमित्तं लृडन्तवाच्यस्य नाम लृडन्तवाच्यस्य निमित्तं लोडन्तवाच्यं भवति इति भावः। तदनन्तरं न इतः इन्वर्टेड् कामा आरब्धव्यं। न चेत् कारकं सर्वान्यत् इत्यस्य व्याख्यानमाह। अत्र पूर्णविरामः अपि नापेक्षितः। न चेत् कारकम् इति डिलीट् कर्तव्यं। कारकम् एतस्मात् अनन्तरम् उपरि अनुस्वारः स्थापनीयः। महन्तः दोषाः अत्र लक्ष्यमाणाः सन्ति। अस्तु, न चेत् कारकं सर्वान्यत् इत्यस्य व्याख्यानमाह यत्रैव कारके लोड् इत्यादि। मूले उक्तं खलु यत्रैव कारके लोड् तत्रैव लृडपि चेत् कर्तरि कर्मणि वा। तर्हि आहत्य सूत्रार्थः कः अवगतः नाम गत्यर्थेभ्यः किमुक्तं गत्यर्थानां लोटायुक्तं नाम गत्यर्थधातुभ्यः विहितः यः लोट् लकारः तेन युक्तं यत्तिङन्तं पदं सम्यक् तत् कीदृशं लृट् लकारे विद्यमानं यत् तस्य सर्वानुदात्तता न भवति। एवं खलु। परन्तु अन्यत् यदि सर्वमपि कारकं न भवेत्, अर्थात् यस्य अर्थस्य कारके लोट् विहितः भवति तस्य अर्थस्य एव कारके लृडपि भवेत्। यत्रैव कारके लोट् तत्रैव लृडपि चेत्। तद् उदाहरणमुखेन यदा वयं द्रक्ष्यामः तदा स्फुटः भविष्यति विषयः।
एवं खलु। उदाहरणं पश्यामः अधुना। उदाहरणं पश्यामश्चेत् व्याख्याता उदाहरणं प्रति इङ्गितं करोति। आगच्छ देवदत्त ग्रामं द्रक्ष्यस्येनमिति मूले उक्तं खलु। आगच्छ देव ग्रामं द्रक्ष्यसि एनम्, एनं ग्रामं द्रक्ष्यसि, एवम् अन्वयः। तर्हि पश्यन्तु, लोटायुक्तं तिङन्तं, लोटायुक्तं तिङन्तम् अत्र वर्तते। नानुदात्तम् अनुदात्तं न भवति। यत्रैव कारके लोट् तत्रैव लृडपि चेत्, नाम यस्मिन् कारके लोट् विहितः वर्तते तस्मिन् कारके एव यदि लृडपि विहितः वर्तते, तर्हि आगच्छ इति क्रियायाः कारकमपि देवः एव वर्तते। द्रक्ष्यसि इति क्रियायाः कारकम् अपि देवः एव वर्तते। अतः व्याख्याता कथयति, पश्यामः। आङ् उपसर्गः गच्छ देवदत्तशब्दयोः पदात् परत्वात् निघातः। अत्र आङ् उपसर्गः एतदनन्तरं पूर्णविरामः स्थापनीयः। आङ् उपसर्गः तदनन्तरं गच्छ देवदत्तशब्दयोः पदात् परत्वात् निघातः, परन्तु मूले देव इति दृश्यते खलु, देवदत्त इति नास्ति खलु, अथवा दत्त इत्येतस्य लोपः स्यात् वा इति, तादृशी लोपव्यवस्था पूर्वं दृष्टा खलु। अस्तु, अग्रे गच्छति। गच्छ देवदत्तशब्दयोः पदात् परत्वात् निघातः, नाम पदात् परत्वात् निघातः भवति, नाम अनुदात्तत्वं भवति। अग्रे गच्छति। ग्रामशब्दः ग्रसेराच इति मन्नन्तः आद्युदात्तः, तेन मन्नन्तः वर्तते तस्य आद्युदात्तता भवति, एवं खलु। नाम आगच्छ देवदत्तः, त्वम् अस्य ग्रामस्य दर्शनं करिष्यसि इति उदाहरणस्य अर्थः अवगतः खलु। तर्हि अत्र आगच्छ अपि च द्रक्ष्यसि, अनयोः उभयोः अपि कर्ता नाम कारकं यद् वर्तते कर्तृभूतं तद् सः देवदत्तः एव अस्ति। गमधातुः गत्यर्थकोऽपि वर्तते, तत्र लोट्लकारोऽपि वर्तते, एवं खलु। अतः तादृशेन युक्तः द्रक्ष्यसि इति लृट्लकारः अपि वर्तते, तिङन्तं तत्। अतः तिङदिङः इत्यनेन तत्र सर्वानुदात्तता प्राप्ता, परन्तु गत्यर्थलोटा लिण् चेत् कारकं सर्वान्यत् इत्यनेन निषेधः भवति द्रक्ष्यसि इत्यत्र, एवं खलु। अतः सतिशिष्टनियमं पुरस्कृत्य स्य इति उदात्तः भवति, ततः शेषनिघातः, ततः स्वरितात्संहितायाम् अनुदात्तानाम् इति उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानं च अवगन्तव्यं द्रक्ष्यसि इत्यत्र। समीचीनं। व्याख्याता कथयति द्रक्ष्यसि इति प्रत्ययस्वरेण मध्योदात्तं, प्रत्ययस्वरेण मध्योदात्तता अस्य भवति, तदेव अधुना च उक्तम्, एवं खलु। अग्रे उह्यन्तां, व्याख्याता कथयति उह्यन्तां देवदत्तेन शालयो रामेण भोक्ष्यन्ते इति। उह्यन्तां देवदत्तेन शालयो रामेण भोक्ष्यन्ते इति उदाहरणमस्ति। नाम इमे शालयः ये वर्तन्ते, नाम शालिधान्यविशेषः, ते एते शालयः उह्यन्तां, केन? देवदत्तेन उह्यन्तां किं? यद् रामेण भोक्ष्यन्ते इमे शालयः इति भावः, एवं खलु। कर्मणि प्रयोगः वर्तते अत्र। उह्यन्ताम् इति लोटि भवति, भोक्ष्यन्ते इति लृटि भवति। तत्र व्याख्याता कथयति वहेः प्रापणार्थत्वेपि गतिर्गम्यते इति गत्यर्थत्वं। नाम सूत्रोक्तानि निमित्तानि खलु सर्वाणि अपेक्षितानि, अतः गत्यर्थत्वम् अपेक्षितम्। उह्यताम् इत्यत्र देवदत्तरामयोः कर्त्रोः भेदेपि लकारवाच्यस्य शालेः कर्मणः अभेदः। लकारवाच्यता प्रकृते शालिरूपे नाम शालिं बोधयति, नाम लकारवाच्यः अत्र शालिः वर्तते, अतः तत्र अभेदः वर्तते इति भावः। नाम एकस्मिन्नेव अर्थे प्रकृते तत्र लकारविधानं कृतं वर्तते इति भावः, सम्यक्। अतः प्रकृते लोटायुक्तं वर्तते उह्यन्ताम्, अतः भोक्ष्यन्ते इत्यत्र तिङतिङः इति या सर्वानुदात्तता प्राप्ता सा गत्यर्थलोटा लिण् चेत् कारकं सर्वान्यत् इत्यनेन निषिध्यते, सम्यक्। अपि च तदेव मध्योदात्तता अवगन्तव्या, अन्ये स्वराः यथा यथमत्र अवगन्तव्याः। ततः अग्रे कथयति, प्रत्युदाहरणं प्रस्तूयते।
गत्यर्थे किं पचदेव दत्त ओदनं भोक्ष्यसे अन्नम् एवं खलु। अत्र पचधातुः यः अस्ति सः गत्यर्थकः नास्ति। लोटी अस्ति, पचदेव ओदनं भोक्ष्यसे अन्नं, परन्तु गत्यर्थकः नास्ति। अन्यानि सर्वाणि निमित्तानि स्युर्नाम, परन्तु पचधातुः गत्यर्थकः नास्ति इति कृत्वा प्रकृते तिङतिङः इत्यस्य निषेधो न भवति, अपि तु तिङतिङः इत्यस्य प्रवृत्तिः भवत्येव। अतः सर्वानुदात्तता भवति भोक्ष्यसे इत्यत्र इति एतस्य तिङन्तस्य इति भावः। सम्यक्। ततः अग्रे अग्रिमं प्रत्युदाहरणं पश्यामः। लोटा किम् आगच्छेः देव ग्रामं द्रक्ष्यस्येनं। तत्र व्याख्याता कथयति आगच्छेरिति लिङयन् लोट्, नाम अयं लिङ् अस्ति। कः आगच्छेः, लोट् नास्ति। तर्हि अन्यानि सर्वाणि निमित्तानि सन्ति चेदपि लोटायुक्तं नास्ति इदं वाक्यम्। अतः प्रकृते द्रक्ष्यसि इत्यस्य तिङतिङः इत्यनेन या सर्वानुदात्तता उच्यते सा भवत्येव। निषेधः न प्रवर्तते निमित्ताभावात्। एवं खलु। अग्रे उच्यते लृट् किम्, लृट् उक्तं खलु, लिण् न चेत् कारकम् इति। लृट् न चेत् इति इत्यत्र लिट् इति उक्तं खलु, तत् कुतः तदुच्यते। आगच्छदेव ग्रामं पश्यस्येनं, वर्तमानसामीप्ये लटु। नैव व्याख्याता कुत्र क्व कथयति द्रक्ष्यसि किं, द्रक्ष्यसि इति क्व आयातम्। गते प्रत्युदाहरणे पुनः गतं प्रत्युदाहरणं पश्यामः। लोटा किम् आगच्छेर्देव ग्रामं द्रक्ष्यस्येनं। किं कथयति व्याख्याता द्रक्ष्यसीति वर्तमानसामीप्ये लट्। लट् क्व अस्ति, वस्तुतः लृट् वक्तव्यं। लटः अपि विधानमस्ति, परन्तु लृट् अस्ति खलु। द्रक्ष्यसि इति लृट् भवति, न तु लट् भवति। अतः इदं परिष्करणीयम् इति मम भाति। अग्रे किमुक्तवान्, लृट् किम् आगच्छदेव ग्रामं पश्यस्येनं। पश्यसि इत्यत्र तु लट् अस्ति एव, अत्र लृट् नास्ति। एवं खलु। पश्यसि इत्यत्र लिटः अभावः वर्तते, नाम सः लट् वर्तते इति कृत्वा लिटः अभावकारणात् प्रकृतसूत्रेण तिङतिङः इत्येतस्य निषेधो न भवति, अपि तु अत्र सर्वानुदात्तता एव भवति इति भावः इति अस्ति। अग्रे किं कथयति आगच्छदेव ग्रामं पित्रा ते ओदनं भोक्ष्यति इति। मूले किं कथयति अग्रे न चेत् इति किं मूले तत्र उक्तं खलु गत्यर्थलोटा लिण् चेत् कारकं सर्वान्यत्। गत्यर्थलोटा गत्यर्थानां लोटायुक्तं तिङन्तं नानुदात्तं। यत्रैव कारके लोट् तत्रैव दृढपि चेत्, तत्रैव दृढपि चेत् इति भवति। तर्हि न चेत् इति ग्रहणं कुतः कृतं कथयति आगच्छदेव ग्रामं पिता ते ओदनं भोक्ष्यते। एवं खलु कथयति व्याख्याता कारकशब्देन सूत्रे कारकव्यक्तिरेव आश्रीयते। तेन कर्तृत्व अभेदेपि व्यक्तिभेदात् कारकभेदः। अवगतं नाम तत्र कारकशब्देन सूत्रे कारकव्यक्तिरेव आश्रीयते। तेन कर्तृत्व अभेदेपि व्यक्तिभेदात् कारकभेदः भवति। यतः अत्र वाक्यं पश्यन्तु आगच्छदेव ग्रामम् आगमनक्रियायाः कर्ता देवः, पिता ते ओदनं भोक्ष्यते भक्षणक्रियायाः तत्र कारकभूतः यः वर्तते सः कर्ता पिता वर्तते। सम्यक्। यद्यपि कर्म उभयत्र वर्तते, ग्रामः तत्र कर्मकारकत्वं भजते, ओदनम् इति कर्मकारकत्वं भवति, परन्तु व्यक्तिभेदः वर्तते। अतः व्यक्तिभेदेन प्रकृते कारकभेदोऽपि वर्तते। अतः व्यक्तिभेदजन्यः कारकभेदः नापेक्षितः। व्यक्तिरपि समाना, कारकत्वमपि तत्र समानत्वमेव, कारकस्यापि समानत्वमेव अपेक्षितं। तत्रैव अयं निषेधः। अतः न चेद् इति किम् इति ग्रहणसामर्थ्यात् आगच्छदेव ग्रामं पिता ते ओदनं भोक्ष्यते इत्यत्र भोक्ष्यते इत्येतस्य तिङतिङः इत्यनेन सर्वानुदात्तता भवत्येव, न तु तत्र किमिति चेत् अयं निषेधः प्रवर्तते। नाम अयं निषेधः न प्रवर्तते इति भावः। अग्रे कथयति
त्वञ्चाहञ्च द्रक्ष्याव एनमिति तत्र मूले उक्तं सर्वं किं नाम सर्वग्रहणं कुतः सूत्रे सर्वग्रहणं कृतमस्ति खलु गत्यर्थलोटालिण्ण चेत् सर्वान्यत् इति सर्वग्रहणं कुतः कृतं तदुच्यमानं वर्तते मूलं पठामः आगच्छदेव ग्रामं त्वञ्चाहञ्च द्रक्ष्याव एनमित्यत्रापि निघातनिषेधो यथा स्यात् यल्लोडन्तस्य कारकं तच्चान्यत्र लिडन्तेन उच्यते अयं भावः वदामि प्रकृतवाक्ये नाम यद् वाक्यमस्ति खलु आगच्छदेव ग्रामं त्वञ्चाहञ्च द्रक्ष्याव एनं तत्र कथ्यते मूले आदौ अवधानं कुर्मः यल्लोडन्तस्य कारकं लोडन्तस्य कारकं किं वर्तते आगच्छदेव ग्रामं देवः इत्यपि देव इति यत् सम्बोध्यमानं वर्तते ग्रामः अपि वर्तते सम्यक् तत् च अन्यत् च नाम तद् यद् वर्तते लोडन्तस्य यत् कारकं वर्तते अन्यत् च अन्यत् नाम यथा त्वम् अहं लिडन्तेन उच्यते लिडन्तेन उच्यते नाम तत्र लिडन्तेन क्रियापदेन तस्य बोधः भवति इति भावः आगच्छदेव ग्रामं तर्हि देवशब्दः यस्मिन् अर्थे प्रयुक्तः वर्तते तस्मिन्नेव अर्थे अत्र युष्मच्छब्दोऽपि प्रयुक्तः वर्तते अतः तद् देवः त्वम् अपि च अहम् एतावन्ति यानि कारकाणि नाम सर्वाणि अत्र कारकाणि बहुविधानि अत्र कारकाणि यानि वर्तन्ते तेषु सत्सु अपि अत्र तत्र निघातनिषेधः अपेक्षितः तदर्थं सर्वग्रहणम् इति भावः एवं खलु तत्र व्याख्यातारं पश्यामः अक्रियमाणे सर्वग्रहणं यत्र वाच्यं न भिद्यते तत्रैव भवितव्यम् इह च भिद्यते वाच्यम् एकत्र एकम् अन्यत्र द्वयमिति निघातप्रतिषेधः न स्यात् क्रियमाणे तु सर्वग्रहणे लोडवाच्यकारकापेक्षया लिडवाच्यकारकाधिक्ये अपि निघातप्रतिषेधः सिद्धः इति अयं प्रतिपादयति नाम तत्र तदेव यद् लोडन्तं कारकं वर्तते यच्च अन्यत् लिडन्तेन उच्यते तस्मिन् सर्वस्मिन् सत्यपि तत्र निघातनिषेधः नाम तिङ्गतिङः इत्यनेन द्रक्ष्यावः इत्यत्र सर्वानुदात्तताया प्राप्ता भवति तस्याः निषेधः भवति इति भावः अतः द्रक्ष्यावः इत्यत्र यथायथं तर्हि स्वरव्यवस्था प्रवर्तते इति भावः एतदर्थं प्रकृते सर्वग्रहणं कृतं वर्तते इति अत्र उच्यते इति एतावान् विशेषः अस्मिन् सूत्रे भवति अग्रिमं सूत्रम् अधुना वयं पठामः अग्रे सूत्रं भवति मूले व्याख्यायां च सूत्रं दृश्यते लोट् च इति लोट् इति प्रथमाविभक्तेः एकवचनान्तं भवति च इति अव्ययपदं भवति तत्र गत्यर्थलोटालिण्ण चेत् कारकं सर्वान्यत् इति सूत्रं तिङ्गतिङः इत्यतः तिङ् नलुट् इत्यतः न अनुदात्तं सर्वमपादादौ इति सूत्रं पदात् पदस्य इत्येतदधिकारद्वयं च अत्र अनुवर्तते सम्यक् अत्र सूत्रार्थः द्रष्टव्यः व्याख्यातादौ किं कथयति तत् पश्यामः लुट् ग्रहणं विहाय गत्यर्थलोटादि सम्पूर्णं सूत्रम् अनुवर्तते ततः लुट् इति नानुवर्तते अन्यत् सर्वम् अनुवर्तते एवं खलु वस्तुतः लुट् नास्ति खलु गतसूत्रे तु लृट् अस्ति लोट् अस्ति अथवा लृट् अस्ति वा न वा अतः अयं दोषः अस्ति वा इति लुट् नास्ति लृट् अस्ति यतः वयं सूत्रमेव पश्यामः खलु गतसूत्रम् अधुनैव पठितं खलु गत्यर्थलोटा लृण्ण चेत् कारकं सर्वान्यत् तत्र लुटः तु चर्चा एव नास्ति अथ लृड् ग्रहणं विहाय गत्यर्थलोटा इति सम्पूर्णं सूत्रम् अनुवर्तते इति वक्तव्यमिति अहं चिन्तयामि सम्यक् अग्रे कथयति तदाह गत्यर्थेत्यादि आगच्छेति नाम सूत्रार्थः द्रष्टव्यः मूले आदौ लोडन्तं गत्यर्थलोटायुक्तं लोडन्तं किञ्चन क्रियापदं तद् गत्यर्थलोटायुक्तं यदि वर्तते नानुदात्तम् अनुदात्तत्वं न भजते
एवं खलु। आगच्छेति उदाहरणं पश्यन्तु मूले आगच्छदेव ग्रामं पश्यसि एवं खलु। अत्र मूले दोषः जातः अस्ति, पश्यसि इति नास्ति, पश्य इत्येव वर्तते, अतः सि इति ततः अपसारणी, अन्यथा लटः तु तत्र प्रसङ्गः एव नास्ति, कथमिदं युज्येत वा न वा। अतः तत्र पश्य इत्येव, आगच्छदेव ग्रामं पश्य, व्याख्याता कथयति कत्यर्थलोटा युक्तं पश्य इति तु निहितमेव इति। अत्रापि पाठः दुष्टः वर्तते, अतः पाठभेदम् अत्र वदामि अहम्। एवमस्ति पाठः, गत्यर्थलोटा युक्तं पश्य इति न निहितम् इति अस्ति। पश्य इति निहितं न तत्र तिङतिङः इत्यनेन प्राप्तः सर्वानुदात्तः यः सः निषिध्यते, अथवा सर्वानुदात्तता या प्राप्ता सा निषिध्यते। पश्य इत्यत्र तु सर्वानुदात्तता न भवति। आम्, अग्रे पाठः एवमस्ति, गच्छेति तु निहितमेव, गच्छ इति यद् वर्तते तत्तु निहितमेव भवति इति खलु। आगच्छदेव ग्रामं त्वं नैव आगच्छद् किम् आगच्छदेव ग्रामं पश्य, आगच्छति गच्छ इति यद् वर्तते तद् आ इत्यतः अनन्तरं वर्तते, अतः तस्य तु सर्वानुदात्तता भवत्येव। पश्य इत्येतस्य सर्वानुदात्तता या प्राप्ता सा न भवति इति अत्र अवगन्तव्यम्। अतः व्याख्या पाठभेदः अवश्यमत्र द्रष्टव्यः, अन्यथा भ्रमः भवति। तत्र दृशधातोः सम्पन्नः खलु पश्य इति अस्ति। अस्तु, ततः न चेत्कारकं सर्वान्यत् इत्येव तत्सर्वम् अत्र अनुवर्तते एव इति भावः। अतः कथयति आगच्छदेव ग्रामं पश्यत्वेनं रामः, पश्यतु एनं रामः। तर्हि आगच्छ इत्यपि लोट वर्तते, पश्यतु इत्यपि लोट वर्तते, गत्यर्थलोट अत्र युक्तिः वर्तते। अतः सर्वान्यत् इति ग्रहणसामर्थ्यात् प्रकृते अपि पश्यतु इत्यत्र निघातनिषेधः भवति। सम्यक्, नाम तिङतिङः इत्यनेन प्राप्तः यः निघातः सः प्रकृते न भवति इति भावः। ततः पूर्वं मया किञ्चन प्रत्युदाहरणं त्यक्तं वा? आमां त्यक्तमेकं। किम्? गत्यर्थेति किं तत् त्यक्तं, तद् द्रष्टव्यम्। एवं खलु मूले पश्यामः उदाहरणानन्तरं गत्यर्थेति पचदैव ओदनं भुङ्क्ष्वैनम् इति। अत्र पच इति गत्यर्थकः नास्ति इति कृत्वा तत्र भुङ्क्ष्व इत्येतस्य सर्वनिघातस्य नाम सर्वानुदात्ततायाः निषेधः न भवति, अपि तु भुङ्क्ष्व इति सर्वानुदात्तताम् एव भजते इति भावः। अधुना अग्रे किमुक्तवान्? लोट् किम् इत्यपि अस्ति खलु। लोट् किम् आगच्छदेव ग्रामं पश्य। वस्तुतः मया पूर्वं दोषः आचरितः, प्रमादः आचरितः, क्षन्तव्यः। अहम् एकां पङ्क्तिम् उल्लङ्घ्य अग्रे गतः। तथा वस्तु आगच्छदेव ग्रामं पश्यसि इति तु प्रत्युदाहरणमस्ति, पूर्वं सम्यगेव अस्ति मूले। आगच्छदेव ग्रामं पश्य, अतः अहं भ्रान्तः, एतां भ्रान्तिं भवन्तः कृपया मा प्राप्नुवन्तु, अधुना स्पष्टीकरणं कुर्वन्नस्मि। अस्तु, आं, तर्हि लोट् किम् इति प्रत्युदाहरणं पश्यामः। आगच्छदेव ग्रामं पश्यसि इत्यत्र लोट् नास्ति, लट् अस्ति, अतः अत्र सर्वानुदात्ततायाः निषेधः न भवति, अपि तु पश्यसि इति सर्वानुदात्ततां प्राप्नोति एव इति भावः। सम्यक्। ततः उच्यते न चेत्कारकं सर्वान्यत् इत्येव, एवं खलु। नाम एतद् अत्रापि अनुवर्तते एव। तेन आगच्छदेव ग्रामं पश्यत्वेनं रामः इति तत्र प्रकृते अपि पश्यतु इत्येतस्य सर्वनिघातस्य इत्यत्र सर्वानुदात्ततायाः निषेधः भवत्येव इति भावः। सर्वग्रहणात्विह स्यादेव आगच्छदेव ग्रामं त्वं चाहं च पश्यावः। तथा न, नाम किमुक्तवान्? न चेत्कारकं सर्वान्यद् इत्येव इति अत्रापि अनुवर्तनसामर्थ्यात् गच्छदेव रामं पश्यत्वेनं
इत्यत्र पश्यतु इत्यत्र एतस्य तु निषेधः प्रवर्तते एव, परन्तु सर्वग्रहणसामर्थ्यात् तु स्यादेव। अतः सर्वग्रहणसामर्थ्यात् आगच्छदेव ग्रामं त्वं चाहं पश्यावः इत्यत्र तु स्यादेव। कः निषेधः? कस्य? कस्याः अनुदात्ततायाः इति भावः। नाम गतसूत्रे ये विषयः विचारितः ते यथावदत्रापि वर्तन्ते इति तावदेव। अग्रे कथयति योगविभागः उत्तरार्थः इति। नाम लोट् च इत्येतस्यापि समावेशः गतसूत्रे एव खलु कर्तुं शक्यते इति चेत् तथा न, उत्तरार्थः कथयति। उत्तरः विकल्पः लोटः एव यथा स्यात् लृटो मा भूत् इति एतदर्थं योगविभागः नाम भिन्नं सूत्रम् अत्र कृतं वर्तते इति भावः। सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरितिमं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च तिङन्तस्वरप्रकरणस्यास्य चतुर्थ एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।